ऐं ह्लौं ऐं नमो भगवती वातालि वातालि वाराहि वाराहि वराहमुखि वराहमुखि अन्धे अन्धने नमः रुन्धे रुन्धने नमः जम्भे जम्भिने नमः मोहे मोहिने नमः सम्भे सम्भिने नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाप्चित्तचक्षुर्मुखगतिजिह्वः संवरं कुरु कुरु शीघ्रं वश्यं ऐं ह्लौं टः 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 हुं अस्त्राय फट् वाराहि अष्टोत्तरशतनामावलिः ओं नमो वराहवदनायै नमः ओं वाराह्यै नमः ओं वररूपिण्यै नमः